येन सर्वनरीन्नस्वा हरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वसिद्धिविनाशनं जयमहं जपे नित्यं अक्षयं सर्वमङ्गलं सर्वसाधननाशनं चिन्तासुखप्रशमनमायुर्वदनपुतं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व दिवस्करं भुवनेश्वरं सर्वदेवतन्मया तेजस्वी रश्मिभावनः ये च हृदयसुरगणान् स्वादिगवस्तिभिः ये च ब्रह्म च विष्णु च शिवस्कन्ध प्रजापतिः ब्रह्मेन्द्रो అని పాల్గొట్టి పదకొండు हरिवांशं सहस्राक्षे सकलशक्तिमरीचिमान् हिरोन्मदनं शक्तिस्त्वष्टामाकाण्डांशुमान् हिरण्यगर्भः व्योमनागस्तमो वेदिवद्विजुषामकारकः घनकृष्टिरः కావాలా కదమ్మా అది మనకి ఏది గోల్డ్ వెళ్ళారు వెళ్ళారు ज्योतिर्गणानां पतये पतये नमः जयाय जय भद्राय भाग्यस्वाय नमो नमः नमो सहस्राक्षो आदित्याय नमो नमः नमो रुद्राय रुद्राय सारंगाय नमो नमः नमो पद्मप्रभुवाय महाराजाय नमो नमः सूर्याय आदित्याय नमोऽस्ते वासवे सर्वभद्राय रुद्राय सम्मुग्नाय हिमग्नाय शिकृष्णाय अमितात्मने कृतज्ञज्ञाय देवाय ज्योतिषापतये नमः सप्तचामीकरवाय वक्नाय विश्वकर्मणे नमस्तमो नमस्तमो विघ्नाय కర్పూరం కావాలి ఇంకా महाभागो रावणं संवदिष्यसि ये मुक्ता तदा కర్పూరం అయినమ్మా కర్పూరం